तोत्वा वशा भवतु भवद भवद्वशा वशा भवदिन्द्रमिन्द्रमभवद्वशा वशा भवदिन्द्रम् इन्द्रमिन्द्रमभवद भवदिन्द्रमेवैन्द्रमभवदिन्द्रमेव इन्द्रमेव स्वेन स्वेनैवेन्द्रमिन्द्रमेव स्वेन स्वेन स्वेनैवैव स्वेन भागधेये स्वेनैवैव स्वेन भागधेयेन स्वेन भागधेयेन स्वेन स्वेन भागधेयेनोपभागधे स्वेन स्वेन भागधेयेनोपभागधेयेन भागधेयेनोपधावति धावत्युपभागधेयेन भागधेयेनोपधावति भागधेयेनेति भागधेयेन धावति धावत्युपधावति सधावत्युपधावति सः धावति धावति स एवैव स धावति स एवैव स एवैनमेनमेव स एवैनम् एवैनमेनमेवैवेयं भूतिं भूतिमेनमेवैव भूतिम् भूतिमेनमेनं भूतिं गमयति गमयति भूतिमेनमेनं भूतिं गमयति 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 भूतिं गमयति भवति भवति गमय कूतं भूतिं गमयति भवति गमयति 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 भवत्येवैव भवति गमयति गमयति भवत्येव भवत्येवैव भवति भवत्येव द्रप्सश्च स्कन्द पृथिवीं पृथिवीं च स्कन्द द्रप्सो द्रप्सश्च स्कन्द पृथिवीं स्कन्द पृथिवीं पृथिवीं च स्कन्द पृथिवीमन्वनु पृथिवीं च स्कन्द पृथिवीमन्वनु पृथिवीं पृथिवीमनद्यां द्यामनु पृथिवीं पृथिवीमनद्याम् अनद्यां द्यामन्वनद्यामिमं द्यामिममिमं द्यां द्यामिमं च देमं द्यां द्यामिमं च सयोनि योनिं च योनिमन्वन योनिं च योनिमनो अनुयो योन्वनुयश्च जयोन्वनुयश्च पूर्वः पूर्वश्च योश्च पूर्वः पूर्वः पूर्वश्च च पूर्वः योनि योनिन् तृतीयन् तृतीयं योनिमन्वनु योनिन् तृतीयन् तृतीयं योनिमनो अनुसञ्चरन्तगुं सञ्चरन्तमन्वनु सञ्चरन्तं द्रप्सं द्रप्सगुं सञ्चरन्तमन्वनु सञ्चरन्तं द्रप्सं सञ्चरन्तं द्रप्सं द्रप्सगो सञ्चरन्तगो दप्सञ्जुहामि जुहामि धप्समु सञ्चरन्तं द्रप्सञ्जुहामि सञ्चरन्तमिति संचरन्तम् दप्सञ्जुहामि जुहामि दप्सञ्जुहाम्यन्वनु दप्सञ्जुहाम्यनो यन्वनु जुहोमि जुहोम्यनु सप्त सप्तानु जुहोमि जुहोम्यनु सप्ता सप्तान्वनु सप्तात्राः सप्तान् सप्तहोत्राः सप्त सप्तहोत्राः अस्तु नमो नमो अस्तु सर्पेभ्यः सर्पेभ्यो अस्तु नमो नमो अस्तु सर्पेभ्यः सर्पेभ्यो अस्वत्तु सर्पेभ्यो ये सर्पेभ्यो अस्वत्तु सर्पेभ्यो ये सर्पेभ्यः सर्पेभ्यो ये के ये सर्पेभ्यः सर्पेभ्यो ये के च पृथिवीं पृथिवीं च के च पृथिवीं पृथिवीं च पृथिवीमन्वनु पृथिवीं च पृथिवीमनु मन्वनु पृथिवीं पृथिवीमनु विद्यनु अन्तरिक्षे अन्तरिक्षे ये अन्तरिक्षे ये अन्तरिक्षे ये अन्तरिक्षे ये अंतरिक्षे अंतरिक्षे ये दिवि दिवि ये अंतरिक्षे ये दिवि दिवि ये दिवि तेभ्यस्तेभ्यो दिवि ये दिवि तेभ्यः भ्यस्तेभ्यो दिवि दिवि तेभ्यस्तेभ्यस्तेभ्यस्तेभ्यो दिवि दिवि तेभ्यः सर्पेभ्यः सर्पेभ्यस्तेभ्यस्तेभ्यः सर्पेभ्यो नमो नमः सर्पेभ्यस्तेभ्यस्तेभ्यः सर्पेभ्यो नमः सर्पेभ्यो नमो नमः सर्पेभ्यो नमः नमः नमः
do ye do rochane rochane do ye do rochane ado rochane rochane do rochane divi chane do rochane divaha rochane divo divo rochane rochane divo ye divo rochane rochane divo ye divo ye ba ye divo ye ba ye ba doryasya ba ye Azoryasya rashmishu zoryasya rashmishu rashmishu yesham Sado apsatso sadah krutam krutagum sado apsatso sadah krutam krutagum sadah krutante bhyaste bhyak krutagum sadah krutante bhyak krutante bhyo namo namah sarpebhyaste सर्पेभ्यो नमः सर्पेभ्यो नमः इति नमः ईशव वनस्पतेन वनस्पते गुम्रन्वन वनस्पतेन वनस्पते गुम्रनो वनस्पते गुम्रनो अन्वित्यनो वटेषु तेषु भावावटेषु शेरते वटेष्ववटेषु शेरते वटेष्ववटे शेरते तेभ्यः तेभ्यः सर्पेभ्यः सर्पेभ्यः सर्पेभ्यो नमो नमः सर्पेभ्यो नमः सर्पेभ्यो नमः सर्पेभ्यो नमः